पंच परमेष्ठी भगवान की जय। देवाधिदेव चिंतामणि श्री पार्श्वनाथ भगवान की जय। परम पूज्य अभीक्षण ज्ञान उपयोगी आचार्य भगवान गुरुवर श्री वसुनंदी जी मुनिराज की जय। आचार्य भगवान श्री कुमुद चंद्र स्वामी विरचित कल्याण मंदिर स्तोत्रम। कल्याणी मंदिरे मुदारे मवति भीति भीता भय प्रदमनिन्दित मंघ्रि पद्मम् संसार सागर निमज्जदशीष जन्तु पूतायमानमभिनम्य जिनेश्वरस्य यस्य स्वयं सूर्यगुरुर्गरिमाम्बुराशि स्तोत्रं सुविस्तृतिमतिर्न विभुर्विधातुम् तीर्थेश्वरस्य कमठस्मये धूमकेतोस्तस्याहमीश किल संस्तवनं करिष्ये सामान्यतोऽपि तव वर्णयितुं स्वरूपमस्मादृशः कथमधीश भवन्त्यधीशाः दृष्टोऽपि कौशिकशिशुर्यदि वा दिवान्धो रूपं प्ररूपयति किं किल घर्मरश्मिः मोहक्षया दनुभवन्नपि नाथ मर्त्यो नूनं गुणान् गणयितुं न तव क्षमिता कल्पान्तवान्तपयसः प्रकटोऽपि यस्मात् मीयेत केन जलधिर्ननु रत्निराशिः अप्युद्यतोऽस्मि तव नाथ जडाशयोऽपि कर्तुं स्तवं लसदसङ्ख्यगुणाकरस्य बालोऽपि किं न निजबाहुयुगं वितत्य विस्तीर्णतां कथयति स्वधियाम्बुराशिः ये योगिनामपि न यान्ति गुणास्तवेश वक्तुं कथं भवति तेषु ममावकाशः जाता तदेवमसमीक्षितकारितेयं जल्पन्ति वा निजगिरा ननु पक्षिणोऽपि आस्तां चिन्त्य महिमा जिन संस्तवस्ति नामापि पाति भवतो जगन्ति तीव्रातपोपहतपान्थजनान्निदाघ्री प्रीणाति पद्मसरसः सरसो निलोपि हृद्वर्तनि त्वयि विभो शिथिल
जन्तोः क्षणेन निविडा अपि कर्मबन्धः सद्यो भुजङ्गममया इव मध्ये भागः मभ्यागतीव न शिखण्डिनि चन्दनस्य मुच्यन्त एव मनुजः सहसा जिनेन्द्र रौद्रैरुपद्रवशतैस्त्वयि वीक्षितेऽपि गोस्वामिने स्फुरिततेजसि दृष्टमात्रे चौरेरिवाशुपशवः प्रपलायमानैः त्वं तारको जिनकथं भविनां त एव त्वामुद्वहन्ति हृदयेन यदुत्तरन्तः यत्त्वादृतस्तरति यज्जलमीश नूना मन्तर्गतस्य मरुतः स किलानुभाव यस्मिन् हरप्रभृतयोऽपि हतप्रभावः सोऽपि त्वया रतिपतिः क्षपितः क्षणेन वेत्यापिता हुतभुजः पयसाथयेन पीतं न किं तदपि दुर्धरवाडवेन स्वामिन्ननल्पगरिमाणमपि प्रपन्नास् त्वां जन्तवः कथमहो हृदये दधाना जन्मोदधिं लघुतरन्त्यतिलाघवेन चिन्त्यो न हन्तमहतां यदि वा प्रभावः क्रोधस्त्वया यदि विभो प्रथमं निरस्तु ध्वस्तास्तदा वद कथं किल कर्मचौरः प्लोषत्यमुत्र यदि वा शिशिरापि लोके नीलद्रुमाणि विपिनानि न किं हिमानि त्वां योगिनो जिने सदा परमात्मरूपा मन्वेषयन्ति हृदयां भुजकोशदेशे पूतस्य निर्मलरुचि यदि वा किमन्या दक्षस्य सम्भवपदं ननु कर्णिकायाः ध्यानार्चिनेश भवतो भविनः क्षणेन देहं विहाय परमात्मदशां व्रजन्ति तीव्रानला दुपलभावमपास्य लोके चामीकरत्वमचिरा
दिवधातुभिताः अन्तः सदैव जिनयसि विभाव्यसि त्वं भव्य हि कथं तदपि नाशयसि शरीरम् एतत् स्वरूपमधिमध्ये विवर्तिनो हि यद्विग्रहं प्रशमयन्ति महानुभावः आत्मा मनीषिभिरयं त्वदभिदबुद्ध्या ध्यातो जिनेन्द्रे भवतीह भवत् प्रभावः पानीयमप्यमृतमित्यनुचिन्त्यमानम् किं नामनो विषविकारमपाकरोति त्वामेव वीततमसं परवादिनोऽपि नूनं विभो हरिहरादिधिया प्रपन्नः किं काचकामलिभिरीशसितोऽपि शङ्खो नो गृह्यति विविधवर्णविपर्ययेण धर्मोपदेशसमये सविधानुभावा दास्तां जनो भवति ते तरुरप्यशोकः अभ्युत्कते दिनपतौ समहीरुहोऽपि किं वा विबोधमुपयाति न जीवलोकः चित्रं विभो कथमवामुखवृन्तमेव विश्वपतत्ते विरला सुरपुष्पवृष्टिः त्वद्गोचरे सुमनसां यदि वा मुनीशा गच्छन्ति नूनमधये वहि बन्धनानि स्थाने गभीरहृदयो दधिसम्भवायाः पीयूषतां तव गिरः समुदीरयन्ति पीत्वा यतः परमसम्मदसङ्गभाजो भव्या व्रजन्ति तरसाप्यजरामरत्वम् स्वामिन् सुदूरमवनम्य समुत्पतन्तो मन्ये वदन्ति शुचयः सुरचामरौघा येस्मै नतिं विदधति मुनिपुङ्गवाय तीनूनमूर्ध्वगतयः खलु शुद्धिभावः श्यामं गभीरगिरिमुज्ज्वलहि
सिंहासनस्थमिह भव्यशिखण्डिनस्त्वाम् आलोकयन्तिरभसीन नदन्तमुच्चैः चामीकराद्रिशिरसि वनवाम्बुवाहम् उत्कच्छता तव शिते द्युतिमण्डलेन लुप्तच्छविरशोकतरुर्बभूव सान्निध्यतोऽपि यदि वा तव वीतराग निरागतां व्रजति को न सचेतनोऽपि भूभुः प्रमादमवधूय भजध्वमेन मागत्य निर्वृतिपुरीं प्रतिसार्थवाहम् एतन्निवेदयति देव जगत्त्रयाय मन्येनदन्नभिनवः सुहृदुन्दुभिस्ते उद्योतितेषु भवता भुवनेषु नाथ तारान्वितो विधुरयं विहताधिकारः मुक्ताकलापकलितो रुसितातपत्र व्याजात्रिधा धृतितनुर्ध्रुवमभ्युपेतः स्वेन प्रपूरितजगत्त्रयपिण्डितेन कान्तिप्रतापयशसा मिव सञ्चयेन माणिक्यहेमरजतप्रविनिर्मितेन सालत्रयेण भगवन् नभितो विभासि देव्यस्रजो जिननम त्रिदशाधिपाना मुत्स्रचिरत्निरचिता नपि मौलिबन्धा पादौ श्रयन्ति भवतो यदि वा परत्र त्वत्सङ्गमे सुमनसो न रमन्त एव त्वं नाथि जन्मजलधे विपराङ्मुखोऽपि यत्तार्यस्य सुमतो निजपृष्ठे लग्ना युक्तं हि पार्थिव नृपस्य सतस्तवैव चित्रं विभो यदसि कर्म विपाकशून्यः विश्वेश्वरोऽपि जिनिपालकदुर्गतस्त्वं किं वाक्षरप्रकृतिरप्यलिपिस्त्वमीश
तदैव कथञ्चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासे हेतुः प्राक्भारसम्भृतैर्नभांसि रजांसि रोषा दुत्थापितानि कमठेन शठेन यानि छायापितैस्तव ननाति हताशु ग्रस्तस्त्वमीभिरयमेव परं दुरात्मा यद्गर्जदूर्जिते घनौघमदभ्रभीमा भ्रशत्तडिन् मुसलमांसलघोरधारम् दैत्येन मोक्तमथ दुस्तरवारिदध्रे तेनैव तस्य जिनदुस्तरवारिकृत्यम् ध्वस्तोर्ध्वकेशविकृता कृतिमर्त्यमुण्डा प्रालम्बभृत् भयदवक्त्रविनिर्यदग्निः प्रीतव्रजः प्रतिभवन्तमपीडितो यः सोऽस्याभवत् प्रतिभवं भवदुःखहेतुः धन्यास्त एव भुवना दीपयेत्रिसन्ध्या माराधयन्ति विधिवत् विधुतान्यकृत्याः भक्त्योल्लसत् पुलकपक्ष्मलदेहदेशः पादद्वयं तव विभो भुवि जन्मभाजः अस्मिन्नपार भववारिनिधौ मुनीश मन्येन मे श्रवणगोचरतां गतोऽसि आकर्णिते तु तव गोत्रे पवित्रे मन्त्रे किं वा विपत् विषधरी सविधं समेति जन्मान्तरेऽपि तव पादयुगं न देवा मन्ये मया महितमीहितदानदक्षम् तेनेह जन्मनि मुनीश परा भवाना जातो निकेतनमहं मथिताशयाना नूनं न मोहति मीरा वृतलोचनेन पूर्वं विभो सकृदपि प्रविलोकितोऽसि मर्मा विभो विधुरयन्ति हि मामनर्थाः प्रोद्यत्प्रबलमुपैति
बन्धगतयः कथमन्यथैति। आकर्णितोऽपि महितोऽपि निरीक्षितोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या। जातोऽस्मि तेन जन बान्धव दुःखपात्रम् यस्मात् क्रियाः प्रतिफलन्ति न भावशून्यः। त्वं नातिदुःखी जनवत्सल हि शरण्या। कारुण्ये पुण्ये वसते वशिनां वरेण्या। भक्त्यानति मयि महीश दयां विधाय। दुःखाङ्करोद्दलन तत्परतां विधि। निःसङ्ख्यसार शरणं शरणं शरण्या। मा सात्ये सादितरिपु प्रथितावदानम्। त्वत्पादपङ्कजमपि प्रणिधानवन्ध्यो। वन्ध्योऽस्मि चेद्भुवनपावन आहतोऽस्मि। देवेन्द्रिवन्द्ये विदिताखिलवस्तुसार। संसारतारकविभो भुवनाधिनाथ। त्रायस्वदेव करुणा हृदमां पुनीः। सीदन्तमध्ये भयद व्यसनाम्बुराशिः। यद्यस्ति नाथ भवदङ्घ्रिसरोरुहाणा। भक्तिफलं किमपि सन्ततसञ्चितायः। तन्मे त्वदेकशरणस्य शरण्ये भूयाः। स्वामी त्वमेव भुवने त्रिभवान्तरेऽपि। इत्थं समाहितधियो विधिवचिनेन्द्र। सान्द्रोल्लसत् पुलककञ्चुकिताङ्गभागः। त्वद्बिम्बनिर्मलमुखाम्बुजिबद्धिलक्ष्या। ये संस्तवं तव विभो रचयन्ति भव्यः। जननयनकुमुदिचन्द्र प्रभास्वरः स्वर्गसम्पदो भुक्त्वा। ते विगलितमलनिचया अचिरान्मोक्षं प्रपद्यन्ते।